इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः सुनीलः जोशी। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणः अध्यक्षतायाम् अद्य नवदिल्ल्यां जम्मू कश्मीरस्य समेषाम् अपि राजनीतिक दलानां नेतृणाम् उपवेशनम्। प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् क्रीडनकानां क्रीडा परम्पराणां प्रौद्योगिकी प्रविधीनां च मेलनम् अस्ति आवश्यकम्। मोदिना अन्तर्जालीय माध्यमेन ऐषमः टॉयकथॉन मेलनस्य प्रतिभागिभिः साकं समभाषितम्। प्रधानमन्त्री प्रत्यपादयत् यत् परम्पराभिः प्रौद्योगिकीय प्रविधिभिश्च आत्मनिर्भर भारताभियानाय प्रोत्साहनं प्राप्स्यते। अशेषेऽपि देशे अधुना यावत् 30 कोट्यधिकानि कोविड सूच्यौषधानि सन्ति वितरितानि। कोविड संक्रमणतः स्वस्थीभूयमानानां राष्ट्रिया परिमितिः प्रतिशतं 0.61%। स्वास्थ्य मन्त्रालय ब्रूते यत् राज्याणां केन्द्रशासित प्रदेशानां च सकाशे 89,00,001 कोट्यधिकानि कोविड सूच्यौषधानि साम्प्रतम् अपि सन्ति समुपलब्धानि। सूचना प्रसारण मन्त्री प्रकाश जावडेकर प्रसन्नतां प्राकाशयत् यत् लोकसेवा प्रसारकयो आकाशवाणी दूरदर्शनयो वार्ता भारते श्रेष्ठ वार्तात्वेन जनमनस्सु विराजन्ते। ओडिशाया पुर्यां भगवतो जगन्नाथस्य प्रसिद्ध स्नान यात्रा समारब्धा। पूर्व ओलंपिक पदक विजेत्री कर्णं मल्लेश्वरी दिल्ली खेल विश्वविद्यालयस्य प्रथमा कुलपतिः विनियुक्ता। भारतेन टोक्यो ओलंपिक क्रीडायाः कृते निज आधिकारिकं गीतं प्रख्यापितम्। अपि च यूरो चषकीय पादक कन्दुक क्रीडा स्पर्धायां फ्रांस जर्मनी पुर्तगाल स्वीडन स्पेन दलानि अन्तिम षोडशे सम्प्राप्तानि। प्रिय श्रोतारः, समस्तेऽपि देशे पुनः समेधमानेन विकरालो कोरोना संक्रमणेन जनसामान्याः भयाकुलाः दरीदृश्यन्ते। अतः भवन्तः प्रार्थ्यन्ते यत् सूच्यौषधम् अवश्यम् एव स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु, सहैव सुरक्षायाः संकल्पत्रयं नूनम् एव परिपालयन्तु, मुखावरकं सन्धारयन्तु, दैहिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी अद्य राष्ट्रिय राजधान्यां दिल्ल्यां जम्मू कश्मीरस्य सर्वैः राजनीतिक दलैः साकं आयोक्ष्यमाणस्य उपवेशनस्य अध्यक्षतां करिष्यति। उपवेशने गुपकारो संयुतेः सदस्याः नेशनल कॉन्फ्रेंस पीपुल्स डेमोक्रेटिक पार्टी सहितानां जम्मू कश्मीरस्य विभिन्न राजनीतिक दलानां 14 नेतारः सम्मेलयिष्यन्ति। नेशनल कॉन्फ्रेंस दलस्य प्रतिनिधित्वं डॉ फारूक अब्दुल्ला, कांग्रेस दलस्य प्रातिनिध्यं च गुलाम नबी आजाद कुरुतः। 21st-2000 वर्षस्य अगस्त पंचम्यां जम्मू कश्मीरत संविधानस्य 70th-300 संख्याकस्य अनुच्छेदस्य अपाकरणस्य केन्द्रस्य निर्णयानन्तरं ऐदं प्राथम्येन एतादृशम् उपवेशनं समनुष्ठीयते। उपवेशनात् प्राक् नेशनल कॉन्फ्रेंस दलस्य संरक्षक डॉ फारूक अब्दुल्ला श्रीनगरे प्रत्यपादयत् यत् सः प्रधानमन्त्रिणः गृहमन्त्रिणश्च समक्षं नैजं पक्षम् उपस्थापयिष्यति। पीपुल्स डेमोक्रेटिक पार्टी इति दलस्य प्रमुखा महबूबा मुफ्ती, या हि अस्मिन् समये दिल्ल्याम् अस्ति, सा आशां प्राकटयत् यत् उपवेशने तस्याः चिन्तानाम् अपि समाधानं भविष्यति। अमुना प्रोक्तं यत् समेषामपि प्रकरणानां समाधानं सम्भाषणद्वारेण एवं भवितुं शक्नोति। अत्रान्तरे निर्वाचनायोगेन ह्यः केन्द्रशासित प्रदेशस्य 90 विधानसभा निर्वाचन क्षेत्राणां परिसीमन विषये जम्मू कश्मीरस्य प्रतिनिधिभिः उपायुक्तैश्च साकं अन्तर्जालीय माध्यमेन विचार विमर्शः कृतः। देशे विगत 24 होरासु 89,64,000 कोविड संक्रमण रोधकानि सूच्यौषधानि जनेभ्य वितरितानि। राष्ट्रव्यापि सूच्यौषध अभियानस्य अन्तर्गतम् अधुना पर्यन्तं 16,00,000 सूच्यौषधानि सन्ति वितरितानि।
स्वास्थ्य मन्त्रालयस्य वक्तव्ये प्रतिपाद्यते यत् देशे ह्यः 54,000+ नूतनानि प्रकरणानि समक्षम् आयातानि सन्ति। सम्प्रति देशे संक्रमितानां संख्या अपचीय 57,27,600+ एव सन्ति अवशिष्टानि। यः 85,88,660 संक्रमितानां स्वस्थीभवनेन साकमेव स्वस्थतां गतानां संख्या समेध्य 63,90,00,000+2,00,000 संजातास्ति। मन्त्रालयेन इदमपि प्रतिपादितं यत् निरन्तरं 42 दिवसे नूतन संक्रमितानां तुलनायां स्वस्थीभूयमानानां संख्या अधिका वर्धते। देशे संक्रमणतः स्वस्थीभूयमानानां परिमितिः समेध्य 0.61% संजातास्ति। देशे सम्प्रति साप्ताहिक कोविड सकारात्मक परिमितिः 0.03% वर्तते। दैनिक सकारात्मक परिमितिश्च 0.91% वर्तते, यद्धि विगत 17 दिनेषु न्यूनतमा वर्तते। मन्त्रालयः प्रत्यपादयत् यत् परीक्षण कार्यम् अपि सत्वरं विधीयते। अधुना यावत् आहत्य 78,41,00,000+ कोविड प्रतिदर्शानां परीक्षणम् अस्ति विहितम्। संस्कृत वार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ च न्यूज ऑन एआईआर इति चलदूरभाषीय चरिष्णुतन्त्रे अपि श्रुतिगम्यो भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् क्रीडनकानां क्रीडायाश्च परम्परा प्रौद्योगिक्याश्च वर्तते विशेष संयोगः। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् परम्परा प्रौद्योगिकी च आत्मनिर्भर भारतस्य वर्तते शक्तिः। तेन उक्तं यत् क्रीडनकानि क्रीडाश्च परम्पराः प्रौद्योगिकी च एकत्र एव योजयन्ति। श्रीमोदिना उक्तं यत् क्रीडानां क्रीडनकानां च क्षेत्रे देशस्य क्षमता निरन्तरं वर्धते। प्रधानमन्त्रिणा अद्य टॉयकथॉन इत्यस्य प्रतिभागिभिः सह वार्ता कृता। टॉयकथॉन इत्यस्य आरम्भः भारतीय मूल्येषु आधारितानां नूतन क्रीडनकानां विनिर्माणस्य उद्देश्येन कृतः आसीत्, यो हि बालकेषु सकारात्मकस्य व्यवहारस्य सुदृढ आचरणस्य विकासो भवेत्। वार्ता अवधो प्रधानमन्त्रिणा एतादृशानां क्रीडनकानां क्रीडानां च बलं प्रदत्तं, यैः भारतीय मूल्यानां वर्धनं भवेत्। ओडिशायाः पुरी नगर्यां प्रसिद्धा स्थानयात्रा आरब्धा। ज्येष्ठमासस्य पूर्णिमातिथौ भगवन्तं जगन्नाथं भगवन्तं बलभद्रं देवीं सुभद्रां सुदर्शनं मदनमोहनं च मन्दिरतो बहिः आनीय परिसरे 78,00,000+ पवित्रजलपूरितैः तेषां स्नानविधिं सम्पाद्यते। स्कंद पुराणे उक्तं यत् राज्ञा इन्द्रद्युम्नेन प्रथमवारं विग्रह प्रतिमानां स्थापनायाः अवसरे अस्य महोत्सवस्य आरम्भः कृतः आसीत्। अयं स्नानानुष्ठान विधि अद्य सायं अवसानं यास्यति। एतादृशी मान्यता वर्तते यत् स्नानयात्रायाः अनन्तरं भगवान् रुग्णो भवति, यतो हि असौ राजवैद्यस्य निरीक्षणे स्वस्थीभवनाय एकाकीं स्थाप्यते। अस्मिन् अवधौ श्रद्धालवः भगवन्तं न द्रष्टुं शक्ष्यन्ति। आयुर्वेदीय चिकित्सानन्तरं भगवान् 15 दिवसेषु स्वस्थः भवति। यद्यपि कोरोना महामार्याः स्थितिं निध्याय सर्वे अनुष्ठानानि श्रद्धालुरहितानि एव आयोज्यन्ते। दिल्ली प्रशासनेन पूर्व ओलम्पिक पदक विजेत्री कर्णं मल्लेश्वरी दिल्ली खेल विश्वविद्यालयस्य प्रथमा कुलपतिः नियुक्ता। पूर्व भारोत्तोलन क्रीडिका मल्लेश्वरी प्रथमा भारतीया महिला वर्तते, यया 2000तमवर्षस्य सिडनी ओलम्पिक्स क्रीडासु कांस्य पदकम् अर्जितम् आसीत्। एकस्मिन् ट्वीट सन्देशे दिल्ल्याः मुख्यमन्त्रिणा अरविन्द केजरीवालेन उक्तं यत् दिल्ल्यां खेल विश्वविद्यालयस्य आरम्भस्य स्वप्नः सम्पूरितो दृश्यते। तत्र हि मल्लेश्वरी वर्यया ट्वीट सन्देशे लिखितं यत् तस्याः प्रयासः भविष्यति यत् देशे विश्वस्तरीयाः क्रीडकाः सज्जिताः भवेयुः, ये ओलम्पिक्स क्रीडासु भारताय पदकार्जनं कुर्युः। अत्रावसरे आन्ध्रप्रदेशस्य राज्यपालेन विश्वभूषण हरीशचन्दनेन खेल विश्वविद्यालयस्य कुलपति नियुक्त्यर्थं मल्लेश्वरी वर्धापिता। इति वार्ताः।